देवी माहात्म्यं कीलकस्तोत्रम् अस्य श्रीकीलकस्तोत्रमहामन्त्रस्य शिवऋषिः अनुष्टुप्छन्दः महासरस्वती देवता मन्त्रोदितदेव्यो बीजं नवार्णो मन्त्रशक्तिः श्रीसप्तशती मन्त्रस्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच विशुद्धज्ञानदेगाय त्रिवेदी दिव्यचक्षुषे हेयः प्राप्तिनिमित्ताय नमः सोमार्थधारिणे सर्वमेतद्विजानीयान् मन्त्राणामपि कीलको सोऽपि क्षेममवाप्नोति सततं जाप्य तत्परः सिद्ध्यन्दुच्चाटनादीनि कर्माणि सकलान्यपि एतेन स्तुवतां देवीं स्तोत्रवृन्देन भक्तितः न मन्त्रो नौषधं तस्य न किञ्चिदपि विद्यते विना जाप्यं न सिद्धेत्तु सर्वमुच्चाटनादिकं समग्राण्यपि सेत्स्यन्ति लोकशज्ञामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम् स्तोत्रं वै चण्डिकायास्तु तच्च गुह्यं चकारसः समाप्नोति स पुण्येन तां यतावन्निमन्त्रणा सोऽपि क्षेममवाप्नोति सर्वमेव न संशयः कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यत्तैषा प्रसीदति इत्थं रूपेण कीलेन मगादेवेन कीलितो यो निष्कीलां विधायैनां चण्डीं जपति नित्यशगा ससिद्धः सगणः सोऽथ गन्धर्वो जायते ध्रुवम् न चैवापाटवं तस्य भयं क्वापि न जायते नापमृत्युवशं याति मृते च मोक्षमाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत ह्यकुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पूर्णम् इदं प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जप्यमिदं शुभम् शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं तत्प्रसादेन सौभाग्यारोग्यमेव च शत्रुहानि परो मोक्षः स्तूयते सा न किं जनैः चण्डिकां हृदयेनापि यस्मरेत् सततं नरः हृद्यं काममवाप्नोति हृदि देवी सदा वसेत् अग्रतो मुं महादेव कृतं कीलकवारणो निष्कीलं च तथा कृत्वा पठितव्यं समाहितैः श्री देवी मागात्म्य अर्गलास्तोत्रम् अस्य श्री अर्गलास्तोत्रमन्त्रस्य विष्णुः ऋषिः अनुष्टुप्छन्दः श्रीमहालक्ष्मीर्देवता मन्त्रोदिता देव्यो बीजं नवार्णो मन्त्रशक्तिः श्रीसप्तशती मन्त्रस्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे सप्तशती पटाङ्गत्वेन जपे विनियोगः। ध्यानौ बन्धूककुसुमाभासां पञ्चमुण्डादिवासिनी स्फुरच्चन्द्रकलारत्नमुकुटां मुण्डमालिनी त्रिनेत्रां रक्तवसनां पीनोन्नतकटस्थनीं पुस्तकं चाक्षमालां च वरं चाभयकं क्रमात् ददतीं संस्मरे नित्यमुत्तरां नायमानितां या चण्डी मधुकैडभादिदैत्यदलनी या मायिषोन्मूलिनी
या धूम्रेक्षण चण्ड मुण्डमतनी या रक्तबीजासनी शक्तिः शम्भु निशम्भु दैत्यदलनी या सिद्धिदात्री परा सा देवी नवकोटिमूर्तिसहिता मां पातु विश्वेश्वरी। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच जय त्वं देवि चामुण्डे जय भूतापहारिणी जय सर्वगते देवि कालरात्रि नमोऽस्तु ते। मधुकैटभविद्रावी विधातृवरदे नमः जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा शिवा क्षमा धात्री स्वागा स्वधा नमोऽस्तु ते। रूपं देहि जयं देहि यशो देहि द्विषो जगी महिषासुरनिर्नाशि भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि द्विजो जगी धूम्रनेत्रवदे देवि धर्मकामार्थदायिनी। रूपं देहि जयं देहि यशो देहि दिशो जगी रक्तबीजवधे देवि चण्डमुण्डविनाशिनी। रूपं देहि जयं देहि यशो देहि द्विजो जगी निशुम्भशुम्भनिर्नाशि त्रैलोक्यशुभते नमः। रूपं देहि जयं देहि यशो देहि दिशो जगी वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी। रूपं देहि जयं देहि यशो देहि दिशो जगी अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी। रूपं देहि जयं देहि यशो देहि दिशो जगी न तेभ्यः सर्वदा भक्त्या चापर्णे दुरितापगे। रूपं देहि जयं देहि यशो देहि दिशो जगी स्तुवन्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी। रूपं देहि जयं देहि यशो देहि दिशो जगी चण्डिके सततं युद्धे जयन्ती पापनाशिनी। रूपं देहि जयं देहि यशो देहि दिशो जगी देहि सौभाग्यमारोग्यं देहि देवी परं सुखम्। रूपं देहि जयं देहि यशो देहि दिशो जगी विदेहि देवि कल्याणं विदेहि विपुलं श्रियं। रूपं देहि जयं देहि यशो देहि दिशो जगी विदेहि द्विषतां नाशं विदेहि बलमुच्चकैः। रूपं देहि जयं देहि यशो देहि दिशो जगी सुरासुरशिरो रत्न निगुष्टचरणिम्बिके। रूपं देहि जयं देहि यशो देहि दिशो जगी विन्ध्यावन्तं यशस्वन्तं लक्ष्मीवन्तश्च मम कुरु। रूपं देहि जयं देहि यशो देहि दिशो जगी देवि प्रचण्डदोर्दण्डदैत्यदर्पणिशूदिनी। रूपं देहि जयं देहि यशो देहि दिशो जगी प्रचण्डदैत्यदर्पग्ने चण्डिके प्रणताय मे। रूपं देहि जयं देहि यशो देहि दिशो जगी चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी। रूपं देहि जयं देहि यशो देहि दिशो जगी कृष्णेन संस्तुते देवी शश्वतभक्त्या दाम्बिके। रूपं देहि जयं देहि यशो देहि दिशो जगी हिमाचलसुतानाथ संस्तुते परमेश्वरी। रूपं देहि जयं देहि यशो देहि दिशो जगी इन्द्राणीपति सद्भाव पूजिते परमेश्वरी। रूपं देहि जयं देहि यशो देहि दिशो जगी देवी भक्तजनोद्धाम दत्तानन्दोदयेम्बिके।
रूपं देगी जयं देगी यशो देगी द्विषो जगी भार्या मनोरमां देगी मनोवृत्तानुसारिणी रूपं देगी जयं देगी यशो देगी द्विषो जगी तारिणीं दुर्गसंसारसागरस्याचलोद्भवी रूपं देगी जयं देगी यशो देगी द्विषो जगी इदं स्तोत्रं पठित्वा तु मघस्तोत्रं पठेन्नरगा सप्तशतीं समाराध्य वरमाप्नोति दुर्लभम्